अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। झारखंड राज्ये निर्वाचन प्रचारः तीव्रः सञ्जातः। राजनाथ सिंहः अथ योगी आदित्यनाथः अद्य राज्ये निर्वाचन प्रचारं कुर्याताम्। तत्रैव मल्लिकार्जुन खड़गे इत्येषः अपि दलस्य प्रत्याशिहितचिन्तने समाचरेत् निर्वाचन जनसभाम्। उत्तरप्रदेशस्य मदरसा इति प्रकरणे शीर्षन्यायालयस्य निर्णयः अद्य इलाहाबादोच्च न्यायालयेन पिधानादेशः प्रदत्तः आसीत्। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य कठोरसन्देशानन्तरं केनडा आरक्षिबलेन उत्थापितः पदक्रमः। हिन्दूमन्दिरे सञ्जाते आक्रमणप्रकरणे 3 संलिप्ताः निगडिताः। विदेशवार्तायां संयुक्तराज्य अमेरिकादेशे राष्ट्रपतिपदनिर्वाचनाय मतदानम् अद्य। कमला हैरिस ट्रम्प इत्यनयोः मध्ये अस्ति प्रमुखा स्पर्धा। पर्वसूचना नहाय खाय इति विशेषगतिविधिना समम् अद्य प्रभृति समारब्धं लोक आस्थायाः महापर्व छठ इति सूर्यषष्ठी। आपणेषु क्रयणार्थं श्रद्धालुसागरः दृष्टिं गतः। इदानीं वार्ताः विस्तरेण श्रूयन्ताम्। झारखंड राज्ये निर्वाचनम् आलक्ष्य प्रचाराभियानं तीव्रगत्या प्रवर्तमानमस्ति। प्रधानमन्त्री नरेन्द्र मोदी गतदिने प्रचारार्थं तत्र सम्प्राप्तः आसीत्। चाईबासा इत्यत्र असौ उक्तवान् यत् ऐषमः झारखंड राज्ये मानरक्षणपरं निर्वाचनम् अस्ति। पूरा झारखंड एक सुर में कह रहा है, रोटी बेटी और माटी की पुकार। झारखंड में भाजपा एनडीए सरकार रोटी बेटी माटी की पुकार। झारखंड में पूरी ताकत से बोलिए साहब, रोटी बेटी माटी की पुकार, रोटी बेटी माटी की पुकार। झारखंड राज्ये विधानसभा निर्वाचनपरे प्रचाराभियाने प्रधानमन्त्री स्वदलाय सजवं सहयोगं कुरुते। प्रधानमन्त्री गतदिने चाईबासा अथ गढ़वा इत्यनयोः स्थलयोः निर्वाचन प्रचारयात्रायां झारखंड मुक्तिमोर्चा दलं भृशम् आक्षिप्तवान्। निर्वाचन जनसभायाः आरम्भं कुर्वन् असौ गढ़वा इत्यत्र जेएमएम कांग्रेस राजद इत्येतेषां दलानां संयुतिं परिवारवादपरां भ्रष्टाचार समन्वितां तुष्टीकरणप्रवर्धिकां च विज्ञापितवान्। प्रधानमन्त्री तत्र लोकान् प्रार्थितवान् यत् एतादृशाः लोकैः सुरक्षितैः भाव्यं तदा एव राज्यस्य विकासः भविष्यति इति। उत्तरप्रदेशस्य मदरसा विधिम् असंवैधानिकत्वेन प्रतिपादनप्रकरणे पञ्जीकृतासु याचिकासु अद्य शीर्षन्यायालयः निर्णयं श्रावयेत्। एषा याचिका इलाहाबादोच्च न्यायालयस्य निर्णयं विरुध्य पञ्जीकृता आसीत्। ध्येयं यत् उच्चन्यायालयस्य लखनऊ पीठेन ऐषमः मार्चमासे मदरसा विधिः असंवैधानिकः कथितः आसीत्। तावत् इलाहाबादोच्च न्यायालयेन उत्तरप्रदेश प्रशासनं निर्दिष्टमासीत् यत् मदरसा स्थले शिक्षाग्रहणं कुर्वतां छात्राणां नियमितविद्यालयेषु प्रवेशस्य व्यवस्थां कुर्यात् इति। विधानसभा निर्वाचनम् आलक्ष्य झारखंड निर्वाचने प्रचारः तीव्रीभूतः अस्ति इति ज्ञातमेव। एतस्मिन्नेव प्रकरणे भारतीय जनता पार्टी दलस्य वरिष्ठनेता अथ रक्षामन्त्री राजनाथ सिंहः अद्य झारखंड राज्यस्य जमशेदपुर इत्यत्र एकां जनसभां सम्बोधयेताम्। राजनाथ सिंहः जमशेदपुरे भाजपा प्रत्याशिन्याः पूर्णिमा साहू इत्येतस्याः पक्षे मतदानं कर्तुं जनान् प्रार्थयेत्। तत्रैव भाजपा नेता अथ उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः झारखंड राज्यस्य कोडरमा इत्यत्र भाजपा प्रत्याशिन्याः डॉक्टर नीरा यादव इत्येतस्याः समर्थने नैर्वाचनिकीं जनसभां कुर्यात्।
सहैव जमशेदपुरे अपि योगी आदित्यनाथः जनसभां सम्बोधयेत्। एतदतिरिच्य योगी आदित्यनाथः हजारीबाग इत्यत्र भाजपा प्रत्याशिनः प्रदीप प्रसादस्य पक्षे तृतीयां जनसभां कुर्यात् अथ लोकान् प्रार्थयेत् यत् ते भाजपा प्रत्याशिभ्यः मतदानं कुर्वन्तु इति। तावत् कांग्रेस दलपक्षतया राष्ट्रीयाध्यक्षः मल्लिकार्जुन खड़गे इत्येषः अद्य झारखण्ड निर्वाचन प्रचारे अग्रत्वं निभालयेत्। खड़गे इत्येषः माण्डु इत्यतः कांग्रेस प्रत्याशिनः जयप्रकाश भाई पटेल इत्येतस्य अथ कांके विधानसभा क्षेत्रतः कांग्रेस प्रत्याशिनः सुरेश बैठा इत्यस्य पक्षे जनसभाः कुर्यात्। तत्रैव कांग्रेस दलस्य महासचिवः सचिन पायलट इत्येषः जमशेदपुरे प्रचारयात्रामाध्यमेन जनता सम्पर्कं कुर्वन् कांग्रेस प्रत्याशिनः डॉक्टर अजय कुमाराय मतानि प्रार्थयेत्। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य कठोर सन्देशानन्तरं केनडा देशे आरक्षिबलेन पदक्रमः उत्थापितः। हिन्दू मन्दिरे सञ्जाते आक्रमण प्रकरणे 3 संलिप्ताः साम्प्रतं यावत् निगडिताः जाताः। केन्द्रीय स्वास्थ्य मंत्री जेपी नड्डाः स्टॉप टीबी पार्टनरशिप इत्येतस्य मण्डलस्य मन्त्रणायाः अध्यक्षतां कृतवान्। असौ टीबी अर्थात् क्षयरोगस्य अवरोधनार्थं भारते समाचर्यमाणानाम् उपलब्धीनां विषये अत्र विज्ञापितवान्। सममेव स्वास्थ्यमन्त्री 100 सदस्यदेशेषु 2000 माध्यमेन स्टॉप टीबी इति सहभागितायाः सबलं समर्थनं कृतवान्। एतस्मिन् उपवेशने क्षयरोगमुक्त स्वस्थ समाजाय च सहयोगात्मकतन्त्रस्य दृढीकरणविषये बलं प्रदत्तं गतम्। उपवेशने अत्र मण्डलस्य कार्यकारी निदेशिका डॉक्टर लुसिका दित्यो इत्येषा अपि उपस्थिता अवर्तत। भारत प्रशासनस्य संस्कृति मन्त्रालयः अन्ताराष्ट्रियस्य बौद्ध परिसंघस्य सहयोगेन नवदिल्ल्याम् अद्य प्रभृति अर्थात् नवम्बर मासस्य 5-6 च दिनाङ्कयोः प्रथमम् एशिवर्ति बौद्ध शिखर सम्मेलनम् आयोजयेत्। एतस्य शिखर सम्मेलनस्य विषयः एशिया क्षेत्रस्य सुदृढीकरणे बौद्धधर्मस्य भूमिका अस्ति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः एतस्मिन् कार्यक्रमे मुख्यातिथिरूपेण उपस्थिता भवेत्। शिखर सम्मेलने एशिया क्षेत्रस्य विभिन्न बौद्ध परम्पराणां मान्यजनाः, विद्वांसः, विशेषज्ञाः, चिकित्सकाः च एकत्र आगच्छेयुः, येन संवादावसराः अभिवृद्धाः भवेयुः। बौद्धमठानां परस्परं समन्वयः अनेन वर्धेत। बौद्धसमुदायः च आगामिभ्यः समकालीनेभ्यः समाह्वानेभ्यः समाधानं कल्पयेत्। बौद्धधर्मणः भारते समग्रे एशिया क्षेत्रे च आध्यात्मिकक्षेत्रे सांस्कृतिकैतिह्ये च अद्वितीयं स्थानं धत्ते। अवधेयं यत् एतत् शिखरसम्मेलनं भारतस्य एक्ट ईस्ट पॉलिसी इत्येतां नीतिम् अपि अभिव्यनक्ति, या हि धम्म इत्यनेन सह एशिया क्षेत्रस्य सामूहिक आध्यात्मिक विकासे आधारिता अस्ति। वक्फ संशोधन विधेयके विमर्शाय निर्मितायाः संयुक्त संसदीय समितेः समुपवेशनं प्रवर्तमानमस्ति। जगदम्बिका पाल इत्येतस्याः अध्यक्षतायां समित्या इस्लाम प्रतिनिधीनां परामर्शाः पृष्टाः। तत्र उलेमा फाउण्डेशन इत्येतस्याः संस्थायाः राष्ट्रीयाध्यक्षः अथ शिया धर्मगुरुः मौलाना कोकब मुज्तबा इत्यसौ उक्तवान् यत् 1950-तमे वर्षे वक्फ अधिनियमस्य अभ्युपगमनानन्तरं तत्सम्बद्धा व्यवस्था नष्टा जायमाना अस्ति। अहम् अनुरोधं करोमि यत् शीघ्रातिशीघ्रम् ऐषमः संशोधितं वक्फ विधेयकं भारत प्रशासनं पारितं कुर्यात्। संयुक्तराज्यामेरिकादेशे अद्य राष्ट्रपतिपदाय निर्वाचनम् आयोजितं स्यात्। एतस्मिन् निर्वाचने डेमोक्रेटिक इति दलस्य प्रत्याशिन्याः कमला हैरिस इत्येतस्याः अथ रिपब्लिकन इति दलस्य प्रत्याशिनः डोनाल्ड ट्रम्प इत्येतस्य मध्ये स्पर्धा अस्ति। तावत् दलद्वयेन अपि मतदातारः अध्यर्थिताः सन्ति यत् ते प्रभूतसंख्यायां मतदानं कुर्वन्तु इति।
संयुक्तराष्ट्रस्य नूतनप्रतिवेदनानुसारेण न्यूनातिन्यूनं 22 देशेषु खाद्यक्षेत्रसम्बद्धायाः असुरक्षायाः व्यापकता इतोपि तीव्रतरगत्या प्रवर्धेत। एतस्मिन् प्रतिवेदने विलिखितं अस्ति यद् विशिष्य पश्चिमदिग्वर्तिनि एशिया महाद्वीपीयक्षेत्रे युद्धादिसङ्घर्षप्रसारकारणात् अथ अन्यत्र ऋतुगतपरिवर्तनवशात् अर्थव्यवस्थागतपतनकारणात् च लक्षशः जनाः खाद्यान्नगतसङ्कटे निमग्नाः भवेयुः इति। संयुक्तराष्ट्रसम्बद्धस्य खाद्यकृषिक्षेत्रगतसङ्घटनस्य अथ संयुक्तराष्ट्रसम्पृक्तस्य एव विश्वखाद्यकार्यक्रमस्य प्रतिवेदनानुसारेण बुभुक्षाशङ्काम् आलक्ष्य चिह्नितेषु क्षेत्रेषु खाद्यगतायाः असुरक्षायाः प्रारम्भिकी सञ्चेतना अपि ख्यापिता अस्ति। अथ सञ्चेतनाम् एतामनुसृत्य तत्कालविशेषसाहाय्यार्थम् अपि अत्र आहूतमस्ति। एतस्मिन् हि प्रतिवेदने तु ऐषमः नवम्बर् मासस्य अग्रिमवर्षस्य मे मासं यावत् तेषु परिचिह्नितक्षेत्रेषु मानवजीवनसंरक्षणाय अथ आजीविकावसरादीनां समुत्थापनाय वैश्विकसमुदायम् अभिलक्ष्य विशिष्य आग्रहः कृतः अस्ति इति अवधातव्यम्। पर्ववार्तायाम् आस्थायाः महापर्वरूपं सूर्यषष्ठीपर्व अद्य प्रभृति समारभते। अद्य नहाय खाय इत्यनेन समारभते एतत् महापर्व। चतुर्दिवसीये एतस्मिन् पावने अनुष्ठाने श्वः खर्ना इत्यनेन पूजाविधानं सम्पन्नं भवेत्। बृहस्पतिवासरे सन्ध्यायाम् अस्ताञ्चलगामिते सूर्याय अथ शुक्रवासरे प्रातः उदीयमानसूर्याय अर्घ्यापणेन सहैव महापर्व एतत् सम्पन्नतां गच्छेत्। एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।